नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। विश्वे स्थितवन्तम् अत्युन्नतं सौरोर्जतापनिलयं निर्माय चैनाराष्ट्रसौरोर्जतापनिलयसङ्घः समुद्रात् 16 उपरि चिङ्हाय् पीठभूमौ एव 100 मेगावाट् शेषियुक्तम् अत्यन्तं बृहत् सौरोर्जतापनिलयं निर्माति। पद्धत्याः पूर्तीकरणात् परं प्रतिवर्षं 50,000 गृहेभ्यः आवश्यकं 100 मेगावाट् सौरोर्जम् उत्पादयितुं प्रदातुं च शक्यते इति विशेषता अस्ति। सौरोर्जतापनिलये भीमाकाराणि दर्पणानि संस्थाप्य तैर्द्वारा सूर्यप्रकाशमाकृष्य तद्वारा उत्पन्नमान बाष्पाणि उपयुज्य यन्त्रसाहाय्येन एव वैद्युतोत्पादनं करोति। साधारण सौरोर्जसम्भरणक्रमात् विभिन्नरीत्या नूतनसाङ्केतिकद्वारा एव अत्र वैद्युतिनिर्माणमिति विशेषता च अस्ति। आशंसाः। बेङ्गलूरुनगरे प्रमुख पञ्चनक्षत्रनिवासस्थानेषु भक्ष्यकर्मकरैः कृतायां परिशोधनायां पुराणभक्ष्यवस्तूनि न्यग्रहन् अवकरक्षयमांसानि उपयोगशून्यानि शाकानि अवसानतिथिम् अतिक्रान्तानि क्षीरोत्पन्नानि च निगृहीतवस्तूनां मध्ये सन्ति। तानि च अत्यन्तं मलिनपरिसरे एव निक्षिप्तानि च। भक्ष्यवस्तुषु च स्खालित्यमुद्रणानि च अपश्यत्। ललित अशोक इति पञ्चनक्षत्र होटल् पाकशालायाम् अवकर 670 किलो मलमांसानि 200 किलो मलिनानि शाकानि 32 किलो मलिनानि क्षीरोत्पन्नानि च न्यग्रहन्। 30 भक्ष्यसुरक्षाकर्मकराः एव पञ्चनक्षत्रनिवासस्थानानि सुरक्षामानदण्डानि उपयोगक्षमतानिर्णयाः पालयन्ति इति व्यवहारे सर्वकारस्य कर्शननिर्देशद्वारा परिशोधनां कृतवन्तः सन्ति। धन्यवादः।